मित्राणि नमः संस्कृताय स्वागतमस्ति भवतां भवतीनां च संस्कृतवार्ताः श्रोतुं सम्प्रति वार्ताः श्रूयन्ताम्। तेलंगाना राज्य निर्वाचन प्रचारः करींनगरम्। भारतस्य प्रधानी नरेंद्र मोदी बुधवासरे तेलंगाना राज्यस्य वेमुलवाड़ा नगरे श्री राजराजेश्वर देवालयं सन्दर्श्य प्रार्थयत। तेलंगाना प्रान्ते निर्वाचन प्रचारार्थं प्रधानी अत्र मंगलवासरे सायं आगत्य राजभवने अवसत्। देवस्य सन्निधाने प्रार्थनायाः अनन्तरं प्रधानी करीमनगर वारंगल नगरयोः निर्वाचन समावेशे भागम् अवहत्। ततश्च विजयवाटिकायां मार्ग शोभायात्रायां भागम् अवहत्। भारतीय जनता पक्षस्य अभ्यर्थिनां परतया निर्वाचने मतदानं कर्तुं राजपेंड्र नगरे च असूचयत्। श्रोतारः अग्रे सरामः। पुतिन पंचमवारम् अध्यक्ष। मास्को। यूक्रेन उपरि युद्धस्य भिन्नमतीयानां विरुद्ध कठिनक्रमाणां स्वीकरणेन प्रशासनाधिकारी दृढतां प्राप्तवान्। रशिया अध्यक्षः व्लादिमीर पुतिन मंगलवासरे पंचमावधये रशिया देशस्य मुख्यस्थो भूत्वा प्रमाणवचनं स्वीकरोत्। अमेरिका प्राय ऐरोप्यादेशानाम् अधिकार ग्रहणस्य बृहत् समारंभः प्राचलत्। यूक्रेन संघर्ष संदर्भे अमेरिका प्राय ऐरोप्यादेशानां बहिष्करणस्य मध्ये एव अधिकार ग्रहणस्य बृहत् समारंभः प्राचलत्। यूक्रेन संघर्ष संदर्भे रशिया देशे सह पाश्चात्यानां बान्धव्यं पूर्वापेक्षया अधिकं शिथिलीकृतम् इति अधिक देशाः कार्यक्रमात् दूरेव वर्तन्त। माकिं 25 वर्षेभ्यः अधिकारे स्थितस्य जोसेफ स्टालिन अनन्तरम् इति अत्यधिक कालं क्रेम्लिन पक्षस्य नायकः पुतिन प्रशासनं निरवहत्। इदानीम् एतस्य प्रशासनावधेः 30-200 वर्षापर्यन्तं वर्तते चेदपि न समाप्यते। 30-200 वर्षपर्यन्तं वर्तते चेदपि न समाप्यते। यतोहि 170 वर्षीयोऽयम् इतोपि अध्यक्षस्थानाय स्पर्धितुं संविधानिकार्हतां प्राप्तवान् वर्तते। आर्थिक पतनात् देशं रक्षितवान् पुतिन रशिया देशं जागतिक भद्रतायै प्रत्याह्वानम् इव न्यरूपयत्। वर्षद्वय पूर्वं यूक्रेन उपरि युद्धं घोषितवान् रशिया देशः तत्र स्वप्राबल्यं प्रदर्शयन् अस्ति। शिक्षक नियुक्ति निषेधः स्थगितः। नवदेहली। शिक्षक नियुक्तौ अक्रमः घटितः इति कारणेन पश्चिम बंगालस्य 25,000 शिक्षकानां नियुक्तिं निष्कास्य कोलकाता उच्च न्यायालयः पूर्वम् आदिशत्। इदानीम् एतद् आदेशं भारतस्य सर्वोच्च न्यायालयः न्यरुन्धत्। परं नियुक्त्याम् अक्रमः सञ्जातः इति गवेषणां कर्तुं सीबीआई प्रति उच्च न्यायालयेन कृतम् आदेशं मान्यम् अकरोत्। अतः उद्योगरहिताः भवामः इति भीत्यां स्थिताः 25,000 शिक्षकाः तत्काले समाधानं प्राप्नुवन्। अन्यत्र अक्रमस्य आरोपं धृतवते पश्चिम बंगाल सर्वकाराय अग्रिमदिनेषु संकष्टम् आपतिष्यति। अक्रमतया नियुक्ताः एतेषां प्रत्येकीकर्तुम् अवकाशो वर्तते इति एकपक्षीयरीत्या सर्वेषां नियुक्तिनिषेधः न युक्तः इति न्यायमूर्तेः डी.वाई. चन्द्रचूड वर्येण युक्तं न्यायपीठं निषेधादेशं न्यरुन्धत्। निर्वाचनम् इदं भारतं रक्षितुं
श्रोतारा ध्यानेन वयं सर्वे पठामः। शृणुमः। एकतः कांग्रेस पक्षः, अन्यतो भारतीय जनता पक्षः। उभयोः कथनानि श्रुत्वा यच्चिन्तनं तल्लेखरूपेण प्रस्फुयते। मोदीवर्य भारतीय जनता पक्षो वा भारतं दुर्दशां नयति। अत्र देशोऽल्पसंख्यकाः विपदि वर्तन्ते। तेषां धार्मिकं स्वातन्त्र्यं बाधितमस्ति। राष्ट्रस्य सम्पन्मूलानि प्रथमं तान् प्राप्नुवन्ति। मोदीवर्य पुनः चीयते चेत् संविधानमेव परिवर्तयति, आरक्षण सौलभ्यं न्यूनयति। मोदीवर्यस्य पुनश्चयनं प्रजाप्रभुत्वमेव संकटे पातयति। अतो मोदीवर्यस्य पदच्युतिः आवश्यकी इति कांग्रेस पक्षस्य नेतारः मुहुर्मुहुः भाषमाणाः पिष्टपेषण न्यायं स्मारयन्ति। ते भारतं रक्षन्ति चेत्, किन्तु मोदीवर्यस्य भाषणे 47-द्विसहस्रतमे वर्षे यद् विकसितं भारतम् आविर्भविष्यति तद्वरिवर्तते। बहुसंख्यकानाम् अविरामो रामो अवतरति। भारतैक्यं रक्षितुं वाञ्छिताः योजनाः समुपलभ्यन्ते। पाकिस्तान वास्तव्याः मोदीवर्यस्य नेतृत्वं दूरदर्शितां च श्लाघन्ति, किन्तु तत्रत्याः नेतारः मोदीविजयं नेच्छन्ति। तन्मते मोदीविजये भारतं जगति शक्तिमत्तमं भविष्यति। भारतस्य अर्थव्यवस्था जगति तृतीयं स्थानं प्राप्स्यति। पाकिस्तानस्य हस्तेषु भिक्षापात्रं शाश्वतं स्थास्यति। पीओके इत्याख्यः भूभागः पुनर्भारत हस्तगतो भविष्यति। इत्थं बहुभिः बहुधा विचिन्त्यते। भविष्यन्तं मोदी विजयं मनसि निधाय। कर्णाटके तु सम्प्रति द्वे अपराध प्रकरणे बहुचर्चिते स्तः। अपराधिने फायाजाय मृत्युदण्डो दीयताम् इति प्रयाच्यते। अपराधी प्रज्वालोपि यथापराधं दण्ड्यताम् इति कथ्यते। प्रज्वल प्रकरणं राजकीय लाभाय उपयुज्यमानं दृश्यते। नृशंसम् हन्तारम् अयाजं विस्मर्तुं विस्मारयितुं च यो यत्नः सोऽस्ति निन्द्यः। द्वयोः प्रकरणयोः अपि नारी रक्षा एव उपरि स्थास्यति। नार्यो रक्ष्यन्ते चेत् देशो वस्तु योग्यो भवति। अग्रे सरामः प्रिय श्रोतारः। T20 उगांडा गणे स्पिनर एन सूगा न्यूयॉर्क अग्रिमये T20 विश्वचषक स्पर्धायै उगांडा गणः प्रकटितः। 43 वर्षीय वामहस्त भ्रमणक्षेपकः फ्रांक एन सूगा स्थानं प्राप्नोत्। जून 1 दिनाङ्कतः अमेरिका वेस्ट इंडीज सहयोगातिथ्ये प्रचलिष्यमाणायां विश्वचषक स्पर्धायां क्रीडकोऽयं ज्येष्ठः क्रीडालु यस्यापि न्यायादर्शस्य ICC विश्वचषकाय प्रथमवारं प्रवेशं प्राप्तम्। उगाण्डागणं ब्रियान् मसावा अग्रे नेष्यति। पाकिस्तान मूलीय रैजाट अली शाह गणस्य उपनायक रूपेण चितो वर्तते। ओम गणे मोहम्मद नरीम नसीम खुशी इति 41 वर्षीयो क्रीडालु वर्तेते। तो अतीत्य फ्रांक सुबुगा स्पर्धायाः ज्येष्ठः क्रीडालु वर्तते। श्रोतारः ध्यानेन शृणुमः वार्ताः। अंतरिक्षयानम् अग्रे सारितम्। फ्लोरिडा भारतीय मूलीयया गगनयात्रिण्या सुनीता विलियम्स युक्तं नासायाः बाह्याकाशोड्डयनं मंगलवासरे अंतिम क्षणे तांत्रिक कारणैः अग्रे सारितम्। उड्डयनात् पूर्वं बोइंग नौकां वहन्त्याम् अटलास V क्षिपण्याम्
आम्लजनक वाल्वन मध्ये तांत्रिक दोषः दृष्टयते उड्डयनम् आकस्मिकम् इव स्थगितम्। एतावता सुनीता विलियम्स सह यात्रिणा बट विल मोरेन सह गगन नौकाम् आरुह्य उपविष्टवती आसीत्। तांत्रिक दोषं संपूर्णतया अध्ययनं कर्तुं समयः आवश्यकः इति तन्त्रज्ञाः अभिप्रायं व्यक्तीकृतवन्तः इति उड्डयनं मे 10 दिनाङ्कं प्रति व्याक्षिप्तम्। प्रिय श्रोतारः, अग्रे सरामः। रफा सीमा इस्रेल वसे पश्यामः। जेरुसलेम गाजापट्टी मध्ये पुनश्च तारक स्थिति। गाजापट्टी मध्ये समरः पुनश्च तारक स्थितिं प्राप्य इस्रेल सेना आक्रमणं कृत्वा प्यालेस्तीन देशस्य रफा नगरस्य सीमानं स्ववशम् अकरोत्। हमाशुग्रैः कदनविरामाय इजिप्त कतार संधाने अनुमतिः सूचितापि इस्रेल सर्वकारः नाङ्गीकरोत्। अतः स्वाक्रमणम् इस्रेल सेना अन्वर्तत। रफा नगरे मंगलवासरे 6 महिलाः 5 शिशून् संयोज्य 23 नागरिकान् अमारयत्। इस्रेल सेनायाः 1940तमेन ब्रिगेड ट्यांकर द्वारा रफा नगरं वशीकृतम् इति गाजां प्रति आगम्यमानानि धान्यानि मूल सुविधा वस्तूनि प्राप्तुं निरोधः सञ्जातः। श्रोतारः, अग्रे सरामः। T20 बांग्ला विरुद्ध भारतस्य जयः। शैले बांग्लादेशस्य प्रवासे विद्यमानः भारतस्य महिलागणः जयदिशि धावनस्ति। चतुर्थ T20 स्पर्धायां डकवर्थ लुइस नियमस्य अनुसारं 54 धावनानां जयं प्राप्नोत्। एतेन सह 5 स्पर्धानां सरण्यां 4-0 अग्रे वर्तते। वृष्टिकारणेन स्पर्धां 14 पर्यासाय न्यूनीकृता। भारतगणः षटस्थोभेभ्यः 22+1 धावनानि समग्रह्णात् चेत् बांग्लागणः स्तोभैरहितो भूत्वा 68 धावनानि प्राप्नोत्। श्रोतारः, अग्रे सरामः। विपरिणाम विषये विचारणास्तु। नवदेहली कोविड वेधौषधेन विरलतया विपरिणामः भवति इति तु सत्यम् इति एस्ट्राजेनेका संस्था ब्रिटन न्यायालये अङ्गीकृतवती। तद्भूमिकायां भारत राष्ट्रेपि कोविशील्ड वेधौषधेन जायमानानां विपरिणामानां विषये विचारणां कर्तुं सर्वोच्च न्यायालयः निवृत्त न्यायमूर्तेः नेतृत्वे विचारणाम् अङ्गीकरोत्। एवम् एतद् वेधौषधस्य स्वीकरणेन मृतव्यक्तीनां कुटुम्बेभ्यः परिहारं प्रदातुं संस्थायै सूचनीया इति गोविन्दन् आवेदनायां विज्ञप्तिम् अकरोत्। श्रोतारः, अग्रे सरामः। अद्यतनीया वार्ता अत्रैव समाप्यते। मिलामः पुनः भिन्ना वार्ता विस्तार श्वः। तावत् मङ्गलं भवतु। जयतु संस्कृतं, जयतु भारतम्। वन्दे संस्कृतं मातरं, वन्दे